ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः श्रीभगवान् वाच अभयं सत्त्वसंशुद्धिर् ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागश्शान्तेरपैषुणम् दया भूतेष्व मार्दवं ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत डम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव अज्ञानञ्चाभिजातश्च पार्थसम्पदमासूरिम् दैवीसम्पद्विमोक्षाय निबन्धाय सुरिमता मा शु च सम्पदं दैवीम् अभिजातोषि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशा प्रोक्त आसुरं पार्थमे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि चाचारो न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहेतुकम् एतान्दृष्टिमवस्तभ्य नष्टात्मानोऽल्पबुद्धय प्रभवन्त्युग्रकर्मानक्षयाय जगतोहिताः काममाश्रित्य दुस्फुरन् दम्भमानमदान्विताः मोहाद्गृहीत्वात् सद्ग्राहं प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमायतावदिति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणाः इहन्ति कामभोगार्थम् अन्यायेनार्थ सञ्चयान् ईदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् ईदमश्चेदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर् अनिश्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि न्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ते नरकेषु च आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ति नाम यज्ञैस्ते दम्भिना विधिपूर्वकम् अहङ्कारं बलं दर्पन् कामन् क्रोधन् च संश्रिताः मात्मपरदेहेषु प्रद्विशन्तोऽभ्यसूयकाः तानहन्द्विशतक्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरिष्वेव योनिषु आसूरिं योनिमापन्ना मूढा जन्मनि जन्मनि मां प्राप्यैव कौन्तेय ततो यान्त्यधमान् गतिं त्रिविधन्नरकसेदन् द्वारन्नाश्वानमात्मनः कामक्रुधस्तथा लोभस्तस्माद्येतत् प्रयन्त्ये यतैर्विमुक्ता कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो या ते परान् गतिं वर्तते कामकारतः न सिद्धिमवाप्नोति न सुखं न तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थित ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि हरि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्री श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्याय ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीकृष्णार्पणमस्तु